ॐ श्री गणेशाय नमः। अथ श्री लक्ष्मी स्तोत्रम्। इंद्र उवाच। ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै शारायै पद्मायै च नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपायै सर्वदात्रे नमो नमः। सुखदायै मोक्षदायै सिद्धिदायै नमो नमः। हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः। कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः। सन्न्याधिष्ठात्रिदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिशाकवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवान्वितं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवीर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्ता स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता मात्रहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो च नः कोऽपि न जीवत्येव निश्चिता सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरीग्रस्तां च विषयां देहि महिमं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितां प्रभावाब्ज प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च इत्युक्ता च महेन्द्रस्य सर्वेश्वरगणेशः प्रणमाम शास्त्रनेत्रो मूर्धान् चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुपरिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः
सन्तुष्टासुरसंसदि ययुर्देवा च सन्तुष्टा स्वं स्वं स्नानं च नारद देवी ययो हरिस्नानं हृष्टा क्षीरोदशायिनः ययुतस्य स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यां यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः 5 लक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्द्रिणाम् सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै शारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्रे नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठात्रे देव्यै महादेव्यै नमो नमः सन्न्याधिष्ठात्रे देव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिशाकवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवान्वितं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवीर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्ता स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता मात्रहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो च नः कोऽपि न जीवत्येव निश्चिता सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरीग्रस्तां च विषयं देहि महिमं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च
सर्वसौभाग्यमीप्सितम् प्रभावाब्ज प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धि परमेश्वरमेव च इत्युक्ता च महेन्द्रस्य सर्वेशुरगणेशः प्रणमाम शास्त्रनेत्रो मूर्धान् चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुपरिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टासुरसंसदि ययुर्देवा च सन्तुष्टा स्वं स्वं स्नानं च नारद देवी ययो हरिस्नानं हृष्टा क्षीरोदशायिनः ययुतश्चेय स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः 5 लक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्द्रिणाम् सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै शारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्रे नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः सन्न्याधिष्ठात्रिदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिशाकवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवान्वितं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवीर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्ता स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता मातृहीनस्नान्धस्तु स चेज्जीवति दैवतः
त्वया हीनो च नः कोऽपि न जीवत्येव निश्चिताम् सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरीग्रस्तां च विषयां देहि महिमं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सिताम् प्रभावाब्ज प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धि परमेश्वरमेव च इत्युक्ता च महेन्द्रस्य सर्वेश्वरगणेशः प्रणमाम साश्रुनेत्रो मूर्धान् चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुपरिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टासुरसंसदि ययुर्देवा च सन्तुष्टा स्वं स्वं स्नानं च नारद देवी ययो हरिस्नानं हृष्टा क्षीरोदशायिनः ययुतश्चेय स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यां यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः 5 लक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्द्रिणाम् सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै शारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्रे नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठात्रे देव्यै महादेव्यै नमो नमः सन्न्याधिष्ठात्रे देव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिशाकवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने काव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत् सर्वे भस्मीभूतमशारकम्
जीवान्मृतं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवीर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्ता स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता मात्रहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो च नः कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरीग्रस्तां च विषयां देहि महिमं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितां प्रभावाब्ज प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धि परमेश्वरमेव च इत्युक्ता च महेन्द्रस्य सर्वेश्वरगणेशः प्रणमाम शास्त्रनेत्रो मूर्धाञ्चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुपरिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टासुरसंसदि ययुर्देवा च सन्तुष्टा स्वं स्वं स्नानं च नारद देवी ययो हरे स्नानं हृष्टा क्षीरोदशायिनः ययुतश्चेय स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यां यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः 5 लक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्द्रिणां सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै शारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्रे नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठात्रे दिव्यै महादिव्यै नमो नमः सन्न्याधिष्ठात्रे दिव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता
सुरभिशाकवां माता दक्षिणा यज्ञकामिनी अदितिर्देव माता त्वं कमला कमलालयी स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवान्वितं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवीर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्ता सबान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता मात्रहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो च नः कोऽपि न जीवत्येव निश्चिता सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरीग्रस्तां च विषयां देहि महिमं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितां प्रभावाब्ज प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धि परमेश्वरमेव च इत्युक्ता च महेन्द्रस्य सर्वेश्वरगणेशः प्रणमाम साश्रुनेत्रो मूर्धान् चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुपरिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टासुरसंसदि ययुर्देवा च सन्तुष्टा स्वं स्वं स्नानं च नारद देवी ययो हरिस्नानं हृष्टा क्षीरोदशायिनः ययुतस्य स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यं यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः 5 लक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्द्रिणां सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः। इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै शारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्रे नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः
कृष्णवक्षःस्थितायै च कृष्णेशायै नमो नमः। कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। सन्न्याधिष्ठातृदेव्यै च शस्यायै च नमो नमः। नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिशाकवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवान्वितं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवीर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्ता स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता मातृहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो च नः कोऽपि न जीवत्येव निश्चितां सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरीग्रस्तां च विषयां देहि महिमं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितां प्रभावाब्ज प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च इत्युक्ता च महेन्द्रस्य सर्वेश्वरगणेशः प्रणमाम शास्त्रनेत्रो मूर्धान् चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुपरिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टासुरसंसदि ययुर्देवा च सन्तुष्टा स्वं स्वं स्नानं च नारद देवी ययो हरिस्नानं हृष्टा क्षीरोदशायिनः ययुतश्चेय स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यां यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः 5 लक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्द्रिणां सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः।
इन्द्र उवाच ॐ नमः कमलवासिन्यै नारायण्यै नमो नमः कृष्णप्रियायै शारायै पद्मायै च नमो नमः पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः सर्वसम्पत्स्वरूपायै सर्वदात्रे नमो नमः सुखदायै मोक्षदायै सिद्धिदायै नमो नमः हरिभक्तिप्रदात्रे च हर्षदात्रे नमो नमः कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः कृष्णशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठात्रिदेव्यै महादेव्यै नमो नमः सन्न्याधिष्ठात्रिदेव्यै च शस्यायै च नमो नमः नमो बुद्धिस्वरूपायै बुद्धिदायै नमो नमः वैकुण्ठे या महालक्ष्मीर्लक्ष्मीः क्षीरोदसागरे स्वर्गलक्ष्मीरिन्द्रगेः राजलक्ष्मीर्नपालये गृहलक्ष्मीश्च गृहिणां गेहे च गृहदेवता सुरभिशाकवां माता दक्षिणा यज्ञकामिनी अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्दाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा च शुभानना परमार्थप्रदा त्वं च हरिदास्यप्रदा परा यया विना जगत्सर्वे भस्मीभूतमशारकम् जीवान्वितं च विश्वं च शवतुल्यं यया विना सर्वेषां च परा त्वं हि सर्वबान्धवरूपिणी यया विना न सम्भाव्यो बान्धवीर्बान्धवः सदा त्वया हीनो बन्धुहीनस्त्वया युक्ता स बान्धवः धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी तथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपता मात्रहीनस्नान्धस्तु स चेज्जीवति दैवतः त्वया हीनो च नः कोऽपि न जीवत्येव निश्चिता सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरीग्रस्तां च विषयां देहि महिमं सनातनी वयं यावत् त्वया हीना बन्धुहीनस्य भिक्षुका सर्वसम्पद्विहीनाश्च तावद्देव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरी कीर्ति देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मे च सर्वसौभाग्यमीप्सितं प्रभावाच्च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमेश्वरमेव च इत्युक्ता च महेन्द्रस्य सर्वेश्वरगणेशः प्रणमाम साश्रुनेत्रो मूर्धान् चैव पुनः पुनः ब्रह्मा च शङ्करश्चैव शेषो धर्मस्य केशवः सर्वे चक्रुपरिहारं सुरार्थे च पुनः पुनः देवेभ्यश्च वरं दत्त्वा पुष्पमालां मनोहरां केशवाय ददा लक्ष्मीः सन्तुष्टासुरसंसदि ययुर्देवा च सन्तुष्टा स्वं स्वं स्नानं च नारद देवी ययो हरिस्नानं
हृष्टा क्षीरोदशायिनः ययुतस्य स्वगृहं ब्रह्मेशानौ च नारद दत्त्वा शुभाशिषं तौ च देवेभ्यः प्रीतिपूर्वकम् इदं स्तोत्रं महापुण्यं त्रिसन्ध्यां यः पठेन्नरः कुबेरतुल्यः स भवेत् राजराजेश्वरो महान् सिद्धिस्तोत्रं यदि पठेत् सोऽपि कल्पतरुर्नरः 5 लक्षजपेन्नैव स्तोत्रसिद्धिर्भवेन्द्रिणाम् सिद्धिस्तोत्रं यदि पठेन् मासमेकं च संयतः महासुखी च राजेन्द्रो भविष्यति न संशयः।